Welcome to Kanchi. Welcome to 7th century South India. Prepare to be surprised by a play that defies expectations. Is the madman really mad? Do the characters really stand by their ideals and philosophy? And have they lost their ska or their identities? Well, these are very interesting questions. Thank you, Althea. What I will tell you is that this play is organized by the Oxford Sanskrit Society, which is a new society recently founded a couple of months ago, or a few months ago really, it's been a bit of a journey, to organize all things Oxford, Sanskrit in Oxford in the one place. Please feel free to look at all our social media, such as Instagram, for instance, Oxford Sanskrit Society, to know more about what we do. We also offer free Sanskrit classes for all, even for absolute beginners. In the meantime, we're really excited to have you here with us for what has now become a tradition both for the AIMS faculty and for Sanskritists more in general in Oxford. The first play was staged in 2020 by Ija Liu, who had the idea of staging Sanskrit plays in Oxford. And we're really excited to be staging our first class, the Matta Vilasa Prahasana. And the last things worth mentioning is that all of this is possible thanks to our funding body, the Van Houten Fund, that kindly offered us a very generous grant, which is going to enable us to produce this play that you will watch tonight for free, as well as many more plays in the next 5 years, which is a really nice thing. So thank you so much for joining us tonight, and let the show begin. पश्यत किमत्र गतते नाटकप्रयोगः एव दृश्यते सत्यमेवेतत् मत्तविलासप्रहसनां प्रयुज्यते किल आश्चर्यं कान् प्रहसिष्यामः गतानुगतं जनबुद्धिं पाषण्डानेव सत्यम् अभिहितम् अत्र काञ्चीपुर्यां शौण्ड सवेश्य कामुक दामुक दाम्बिक सौगतय पर्यटन्ति तन्न स्मरत सत्रे खलु प्रतिपादितम् एव प्रहसनलक्षणम् मालती पठ्यतामेतत् भवतु गुरुचरणः भगवत्तापसविप्रैः अपि हास्यवादसम्बद्धं कापुरुषसम्प्रयुक्तं परिहासाभाषणप्रायम् अन्यं तु न स्मरामि क्षम्यताम् भवतु यज्ञदत्त भवान् तच्छेषं स्मरति ओम नाट्यशास्त्रे ष्टादशाध्याये एतत् उक्तं भवति अविकृतभाषाचारं विशेषभावोपपन्नचरितपदं नियता वस्तुविषयं ज्येष्ठनपुंसका साधु यज्ञदत्त साधु अत्र का वार्ता कथनीयेति स्मर्यते उत्कर्ष निशङ्कां स्मरामि गुरु लोकोपचारयुक्ताय वार्तयश्च दम्भ संयोग सा प्रहासने प्रयोजयो धूर्त प्रविवाद संपन्ना उत्तमं भट्टो उत्तमम् गुरवः कदा प्रयोगारभ्यते पश्यत सूत्रधारी उपसर्पति आश्चर्यम् प्रस्तूयते प्रयोगः उपविश्यतामार्यमिश्रैः उपविशामस्तावत्
भाषा वेशवपुः क्रिया गुणकृतान् आश्रित्य भेदान् गतम् भावावेशवशादने करसता त्रैलोक्ययात्रामयम् नृत्तं निष्प्रतिबद्धबोधमहिमा यः प्रेक्षकश्च स्वयं सव्याप्तावनिभाजनं दिशतु वो दिव्यः कपाली यशः। भो समासादितः खलु मया यवीयां संयुवानमधिकृत्य समुत्पन्नव्यलीके मे भर्तरि युक्ततरः प्रसादनोपायः यत् शिरस्याद्य वयं प्रेक्षाधिकारे परिषदा नियुक्ताः स्मः तद्यावत् एनम् उपसर्पामि। आर्य इतस्तावत्। अय्ये किञ्चिरस्य कालस्य जोवनगुणभर मत्तविलासपाषणं दम सेतुमादाचि यथाह भवान् तेन एव दावदंसेहि जो त्वरमैतवो त्वया सह दर्शयिष्यामीति। किं तेन एवं युक्ता सा? एवमेतत् अपि च तत्र गतो महान्तम् अनुग्रहं लप्स्यसे। तव एव क्वेदं जुजे भवन् किमिव न युज्यते त्वत्प्रयोगपरितोषिता परिषद् अनुगृहीष्यति इति। एवं लब्धो अयमिस्सानं प्रसादो बाढं लब्धः जै एवं किं देमि खाणिं देमि अलहं प्रियाख्यानिक पुनरुक्तेन पश्य उद्भिन्न रोमाञ्चकपोलरेखम् आविर्मयूखस्मितमञ्चितभ्रू लब्धापते दुर्लभमाननं ते भूयोऽपि किं प्रार्थयितव्यमस्ति। किं दायि अय्याय पौजिलो ननु त्वयैवाभिहितं मत्तविलासप्रहसनमिति। नूनं मिस्सं पक्वादि मे कोवो जेण अभिप्प अनुरूपं बढ़ावितो मी अय्ये कदमोनुसो कवि जो इमाय किदी पासिदी भवन् श्रूयताम् श्रूयताम् पल्लवकुल धरणिमण्डलकुल पर्वतस्य सर्वनय विजित समस्त सामन्त मण्डलस्य आखण्डल समपराक्रमिश्रयः श्री महिमानुरूप दान विभूति परिभूत राजराजस्य श्री सिंह विष्णुवर्मणः पुत्रः शत्रु षड्वर्ग निग्रहपरः परहित परतन्त्रतया महाभूत सधर्मा महाराजः श्री महेन्द्र विक्रमवर्मा नाम। अपि च प्रज्ञादानदयानुभावधृतयः कान्तिः कला कौशलम् सत्यं शौर्यममायता विनय एत्येवं प्रकारा गुणा प्रार्थस्थितयः समेत्य शरणं यातायमेकं कलौ कल्पान्ते जगदादिमादिपुरुषं सर्गप्रभेदा इव किञ्च आकरे सूक्तिरत्नानां यस्मिन् गुणगरीयसाम् अर्घन्ति बहु सूक्तानि सता सारलघून्यपि। होदु गच्छामो नूनं किं दानि अय्याय विलम्ब्यति नम अपूर्वदाय तुर्यम् अनुष्ठितव्यो अम्पो अहं तु सम्प्रति सङ्गीतधना कविगुणकथयास्मि विघ्नतां नीता युवति तथैष सुरया कपालविभव कपालीव। ये देव सौमे सत्यमेवायत तपसा कामरूपता प्राप्यत इति यत्त्वया विधिवदनुष्ठानेनान्य एव रूपातिशय प्रतिपन्न तव हि उद्भिन्न श्रमवारि बिन्दुवदनं सभ्रूलता विक्रमं खेलं या तम कारणानि हसितान्य व्याक्तवर्णा गिरः रागा क्रान्तम धीरतारमलसा पाङ्गं युवान्नेत्रयो हंसो हान्तविलम्बिनश्च विगलन् मालागुणा मूर्धजा। मत्तन्नियमं बनासि किमाह भवति? न किञ्चि बनामि। इन्नु खलु मत्तोऽस्मि।
Bāvam, parimbamahi, puri. Purovadami dia. Avalammadani mam. Priye, tathasthu. Priye Somadeve, che cupitasi? Yadavalambitum pasarpato me duri bhavasi. Aonuku adakova Somadeva. Jatui si sena panamya anuniyamana vidurihoi. Nanu, tvamevasi Somadeva. Nahi. Deva Soma. Nantaha vallaha Somadeva. Narradima manamakinapitadum. Priye, sulabhapadaskalito madoyam tavataratarat. Diktyanatum. Katham adhyadosho mam samkramayati. Bhavatu. Adhi pravati madhyadosha niveshanat. Nivattos. Mama karanadu vadabangena. Tavo candidum. Priye, Drishna. Namah Shivaya. Priye, Peya Sura. Priyatamamukhamikshitavyam. Grahya Swabhava Lalito Vikritascha Veshaha. Yenedamidrishamadrishyata mokshavartma. Nirghayurastu Bhagavan Sapinakapanihi. Bāvam, nantaha panidavam. Agante mokamagam annaha vanna anti. Priye, tava khalu mithyadrishtaya. Kuta karyasya nisamsayamatma heto. Sarupatam hetu birabhyupetya dukkasya karyam. Sukhamāmananta svenaiva vakyena hatavarata. Santam pāvam. Santam papam priyena khalu te papa kshepamukhena vidatum arhanti. Ye brahmachari, keshamirloka, maladharana, bhojana velaniyama, malinapata paridhanadivi pranina parikleshayanti. Tadaitayani maham kutirta sankirtanopahatam jevam suraya prakshalayitum ichchami. Tena hi annandanim surapanam gacchamo. Priye, tatha. Aho nu khalu vimana shikhara vishranta sandigdha mridanga shabdasya madhusamaya nirmana matrikayamana malyapanasya kusumashara vijaya ghoshanayamana varayavati kanchiravasya kanchipurasya paravibhuti apicha Niradishayamanantam Saukyamapratyamikam Samadhigata satatva Menire munindra Tadihangiravashesham Drishtametattu chitram Yadudakarana bhogyam Amabhogatmakansa. Bāvam, bāvadi varunivya anuvagiyam ahorakanchi. Priye, Vasya Esha surapano yajnavata vibhuti manukaroti Atrahi Vajastambho Yupa Sura Soma Shanda Rittvija Chashakash Chamasa Shulyamangsha Prabhrataya Upadangsha Havirvishesha Mattavachanani Yajungshi Gitani Samani Unanka Sruva Darshogni Surapanadipati Yajamana Aham yajamana eva. Amyaham pitta pikka ruddabhao tavisari. Aho Arsaniyani Ratamarta Vakarananughatani Vividangahara Vachana Bhruvikarani Uchitaika Hastavalambitottariyani Vigalita Vasana Pratisamadhana Vishamitalayani Vyakurita Kanthagunani Matta Vilasa Nrittani. Aho kurasyo ayo. Esha Bhagavati Varuni Chashakeshwa Varjita Pratyadesho Mandanana Anunayo Pranayakupitana Parakramo Yauvanasya Jivitam Vibramana Kim Bahuna
मिथ्या विलोचन त्रिलोचन भावकेन भस्मीकृतां मदनमूर्तिमुदाहरन्ति स्नेहात्मिका तदभितापवशाद्विलीना सेयं प्रिये मदयति प्रसभां मनांसि Bhavam giungere edam nahi lo vyara niradu lo vanao lo vinasi. प्रिये भवती भिक्षां देहि भवती भिक्षां देहि एषः प्रतिगृह्णामि प्रतिगृह्णातु भवम् प्रिये त्वमेकपादम् Mamina peccami. तस्मिन्नेव सुरापर्णो विस्मृतः तर्कयामि भवतु प्रतिनिवृत्तिदर्शः Bhav, adamoku eso adaro vanidai bikkai apadigaho himnari karamha. एव आपद्धर्मं प्रमाणीकृत्य गोशिङ्ग्रेण प्रतिगृह्यताम् Bhavam taha. कथम् अत्रापि न दृश्यते भो माहेश्वरः माहेश्वरः किम् अस्मदीयं भिक्षाभाजनं भवद्भिः दृष्टं किमाहुर्भवन्तः न खलु वयं पश्यामः इति तपोस्मि प्रष्टन्ने तपः केन अहमिदानीं कपाली भविष्यामि कष्टम् येन मम पानभोजनशयनेषु नितान्तमुपकृतं शुचिना तस्याद्य मां वियोगः सन्मित्रस्येव पीडयति कष्टम् भवतु अस्ति लक्षणमात्रं न मुक्तोऽस्मि कपाली संज्ञया Bhavam kenako gahidam kavalam. प्रिये शूल्यमांसगर्भत्वात् तर्कयामि शुना वा शाक्यभिक्षुना वेति Tena hi annisananimittam sabbam naim ganchiyuram parimbama. प्रिये तथा अहो अहो वासस्य धरदास सेठिडो सव्वा वासा महादंड महिमाणो जहिमये अभिमत बंद गंधरसो मंस मच्छ पार बहुड़ो पिंड वादो अहम समासादितो जावदाणी राहव्यारमेव गच्छामि भो परम कारुण्येन भवदातः गणेन प्रासादेषु वासो सुभिः शय्येषु पंजकेषु शयनं पुवनये भोयणम् अवरणेषु रसानि पानानि पन सुगंधवं हियन्तं बोलनं सनः वसन परिधानम् एदेहि उदेसे हि भिक्खु संगस्य अनुग्रहं करन्तेन कहिं नु इति आसुरावाण विहाराणि चरतिष्ठम् अहव काम समयो इदं न पेक्षति अवश्यमेदेहि दुष्टबुद्धत्वरेहि विरुच्चायेहि आहारं तरुण जगाणं मच्छरेण पीडिया पुत्थयेषु इत्यासुरावाण विहाराणि परामिठानि चितक्केमि कहिमनु अगट्टे मूर्पटं समासादेयं ततो सम्पूर्णं बुद्धवाणं लोये पासन्तो संगोवारं करिष्यम् नमो बुद्धाय नमो बुद्धाय नमो बुद्धाय Bhavam peka peka eso rattapado imassin visatta purisa sampade ramarke sankudata savvango upaya pakka sancharida dikki sankida pada vikhevo turiyam gacchayu प्रिये तथा किञ्चास्य हस्ते जीवरन्तं प्रज्वालितं किमप्यस्ति वा Tena hi alam dhyasadya janimo. प्रिये तथा भो भिक्षोदीप्ता लब्धं कपालम् अस्य हि मद्दर्शजनितभयात् त्वरा एव साक्षात्शक्तित्वं दर्शयतीव
Gurta kagamishyasi. Cavalius, Kim etam? Mama evam. Oh, Laliruva oasia. Bhiksho darsyatava yavate panavachivaranta prachaditam drashtumichhami. Ma evam. Kim pekkasi? Bikka bhalam khuetam. Ataiva drashtumichhami. Cavalier, aus. Pachadam khuetam nitavam. Nunam evamadi bahuchivradharanam buddhenopadishtam. Satyamidam. Idam tat samvrata satyam paramartha satyam shrotumichhami. Bhodu ettavopahyaso. Adhikamate vikavela sayamya. Durta kagamishyasi. Karapatayeti vaktavyam. Athava karapatayad buddha eva adhika. Kutaha Vedantebhyo grihitvarthan yo mahabharatadapi vipranam nishatam eva kritavan kosha sanchayam. Tathametasya tapasvinaha papam na shamyati. Bhavam, parissantu viarakiasi. Naedam kavalam suholam, ta edina gosingena suram pipya. Jadabalo bhavya, ibina saha vivadam karehi. Kariye. Tha. Priye, tvaya bhi shama dono ne karna. Bhavam taha. Ayam sparkava pakay. Samvibhaga pradhana susiddham. Sheshamacharyaya pradiyatam. Jambhava manaveya. Ganadu bhava. Ettavo doso. Mahajana pekkisati. Bodhi, mama evam. Ramaradhyaram. Tansa. Kudodetyani bhadevan. Etasyecha virodini vak mukha prasikhe skayat. Idanim natti de karuna. Kathamasti karuna yadi vitarago bhavishyami. Vidragina vidroso vihotavam. Vitarosho vishyami yadasvakandasya. Kim desam. Kapalam. Kavalam. Kam kavalam. Tam kapalam ityaha. Athava yuktametat. Drishtani vastuni mahi samudra mahi dharadini mahanti moha apahnuvanasya sudhakatam tram alpam nanihnotu malam kapalam. Bhavam laliyamanu daisari. Tena hi edasa thadu achindya gachamo. Yetatha. Bittakal kavaliyam. Ha, patitosmi. Agam buddhasya vinnanam. Jed mundanam dittam. Pashyantu Maheshwara. Etena dushta bhikshunamadarakena nagasenena priyatama panigrahanam kriyamanam. Cavalier, mama evam. Dhammo ko ahadam. Isam patidad kampa. Nanmaham purva patidasmi. Bhavatu. Idanim. Tava shirakapalam. Mama bhikshakapalam bhavishyati. Tukam. Pashyantu Maheshwara. Esha dushta bhikshunamadarako mama bhikshakapalam mushitva datum nechati. Idanim ahamapi akroshishe. Abrahmanyam! किमर्थमाकन्दसि Oh, Brukalpa! Esha dushta bhikshunamadarako nagaseno mama bhikshakapalam charitva datum nechati. यदस्माभिः अनुष्ठेयं गन्धर्वैः तदनुष्ठितं एष दुरात्मा तां शौरिकस्य दासीमहमदयितां जीवरान्धदर्शितया आकर्षति काकर्ण्यो बहुचो गामग्राममष्टयेव तदिदानीं प्रतिहस्ति प्रोत्साहनेन चतुर्पक्षं ध्वंसयामि गुणागसेन अपिवमेतद् यथायमः भवमपि एवं भ्रासि अदिन्ना दान वेरमणं सिक्खापदं मुधावादा वेरमणं सिक्खापदं
अब मत जाइए वीरमणम सिक्खापदम अपराधिपाद वीरमणम सिक्खापदम अकाल भोजनम वीरमणम सिक्खापदम आहारम बुद्ध धम्मम शरणम गच्छामि। सत्यसोमा ईदृशेषां समयः किमत्र प्रतिवचनम्? अस्माकमनृतं न वक्तव्यमिति समयः। उभयमपि पन्नं उचितनिर्णयोपायः। भो बुद्धवारं प्रमाणीकरन्तो भिक्खु सुराभारं गणति इति को हेतु नहि प्रतिज्ञामात्रेण हेतुवादिनः सिद्धिरस्ति। प्रत्यक्षे हेतुवदनं निरर्थकम्। श्रुतं भवता? एदं कवालं पर केरम बालम् एतस्सः ते जीवन्तपच्छादिनं कबालम्। येन हि दर्शयतावत् पश्यन्तु माहेश्वर कापालिकेन कृतमन्याय्यम् अस्य वदन्तस्य साधुवृत्तताञ्च। अदिन्नादानं वीरमणं सिक्खापदं मुधावादा वीरमणं सिक्खापदं अभमचय्य वीरमणं सिक्खापदं अपाणादिपादा वीरमणं सिक्खापदं अब अकाल भोजनं वीरमणं सिक्खापदं आहारं बुद्ध धम्मं शरणं गच्छामि। हद्दी लज्जितवे काले नच्चदी। हाँ? कौन नृत्य? हाँ? मम नष्टभिक्षाभासन कुतूहल दर्शन प्रयुक्तया धर्मस्य नृत्यबुद्धिः प्रीतिलतया विलसिते। भवं केन कारणेन एदं न लक्ष्यते पर आचिक्कतु भवं आचिक्कतु इमस्य आम वर्णो ननु दृष्टमेव किमत्र वक्तव्यं काकादपि कृष्णमिदं कपालं। तेन हि इदं मम केरम् इति स्वाम उपगतम्। सत्यम् अभ्युपगतं तवर्णान्तरकरणे नैपुण्यम्। कुतः यदि तदासीत् प्रथमं स्वभावतो मृणालभङ्गच्चविचोरमम्बरं ननु त्वयानीन अचिन्त्यकर्मणा तदेव बालारुणरागतामृताम्। अपि च आवृतं बहिरन्तश्च कषायेणानपायिना किं प्राप्तं स्यात् कथं नाम कपालमकषायितम्। इदं हि मन्दपात् समलाकलसम्पन्नदाय कमलासनस्य सकवलनुपवस पुनः मासि सोमदं सनस्य नित्यसुरागन्धिनो एतस्य मलिनसंसर्गेण इय ईवसि समुत्थानुत्था। ये लमलं सन्तापेन पुनः शुचिर्भविष्यति। श्रूयन्ते हि महान्ति भूतानि प्रायश्चित्तैरपनीतकल्मषानि भवन्ति। तथा हि आस्थाय प्रयतो महाव्रतमिदं बालेन्दुचूडामणिः स्वामिनो मुचे पितामहशिरश्चेदोद्भवादेन स नाथोऽपि त्रिदिवौकसां त्रिशिरसम् अष्टुस्तनूजं पुरा हत्वा यज्ञसतेन सन्तदुरितो तेजे पुनः पुण्यताम्। भो भृकल्प नन्येवेतत् उभयमपि आगमानुगतमभिहितम्। बोधु वर्णो दाव मय कितो इमस्य संठान परिमाणं के निमित्तम्। माया संतान संभवा खलु भवन्तः। केत्यं वेलं भवन्तमकोस्सामि गदु भावम्। तेन बुद्धेनापि दानपारमिता पूहिता। एवं गदे किं दानेन शरणं ननु बुद्ध धर्म संघ नायं व्यवहारमेव परिच्छेत्तुं शक्यते। प्रतिकरणमेव व्यास्यामः। परं च एवं नमो कमलस्य कोऽपि प्रायः एषो हुना अनेन विहारभोः समतिगतवित्तसञ्चयो जाः काममलिकर्णकारुण्यानं मोहानि पूरयितुं पारेति। अम्याहं पुनः हरिचम्म भूतिमत्तविभवस्य दारिद्र्यकवलयस्य परियार्यानं कोवेत्तविभवो अधिकरणं भविष्यतु। नेतदेवम् अजिम्मय सारगुरुभिः स्थिरैः श्लक्ष्णैः सुजन्माभिः तैर्धर्मोद्धारितेस्तम्मय प्रसाद इव साधुभिः। ये कृतमनेन न कुतश्चित् न्यायवृत्ते भयं नास्ति। भवं
तुम दावा को दो होगी बाद में। Yes, dutta kukkule. Sulle maandra gabhangvaram ganiya daavashi. Daashiye putta, dahangame shishi. Yeshe daaningvaram nikkiviyam kaida kama. Ahimahamahavai. Mina patarnainadantaani se pandasham. Kvala munchia palashi. Matedo kukkule. Idu shenenu mausulatinena maesha vilosam karleshi. Grama shura maruya. Harivamsya lavarambara. Shakka shudeti mingale. Ahide. Nameshe. Mushla sama vishala lamhate dadulle me shakhi. Ahva. Te lokka mena bolakka masha Shakira. Kim ka yam evam galisham. Krakadiya shesham mamsha khandam khadisham. Eshe mamta leshi. Murkha. Tutrala. Kramasinha. Kashava. Ore okuaham. Bimashin nasha gudda oya. Kahir shula uveshtavino. Shadam bishadam evandime. Shadam shabagdhanani. Shaghabishanam Maheram Shami Aham Maholaye Kukura. Bahadi, Bashina Bata. Imashimon Shakari Mareha. Ishakon Harmani, Yashanandi, Shapami. अयमुन् मत्तगः इत्येव वर्तते य एकः निर्विष्टोजनचित्रचीवरधरो वृक्षैनिदान्ताकुलैः केशैरुज्झतभस्मपांसुनिशैः निर्माल्यमलाकुलैः उच्छिष्टासनलोलुपैर्बलिभुजा मन्वासमनुगुणैर्भूयान् ग्रामविसारसञ्च इव भ्राम्यन्मनुष्याकृतिः Mahashala, Jindala Kukurasha. Ahiram, Elam Kahalam, but he can't do Baba. Patre Patipadita. Mahabamara, but he has ऐसो महापासु वदो एतस्य जोगो Mahadeva, but he has Esho de Anjali. Sumati Kapalam. Bhagavat Prasada. Punarapika Pali Samgata. Tase Putra Vishamalehe! Eshayama Purusho, Mama Jivitam Harati, Abhivadyetam Bhavatu, Amadesa! Adishta Jalmatishta, Kishamamundandi! Nasmadiyam Kapalam Dattva Gamyatam. Murha! Kimna Pekashi! Swarnabhanam Kuedam! Idam Suvarnabhanam Kirakam. Idina? Suvarna Varna Patavudena, Suvarna Kara Avutaena, Suvarna Bhanam Thi Bhanami. किम भणासी Suvarna Bhanam Thi. किम आम मत्तो
मतोति बहुशो एदं साधु शृणोमि एदं दानेषि मतः येषा कुड्डीनंतर येतो शीघ्र योगमितं गदा प्रसादे अहो आश्चर्यं पर्वक्षेण लाभेन परितुष्टं मे चिरं मया सरितमखण्डितं तपो महेश्वरे भगवति भक्तिरस्ति मे तिरोहितः स तु सहसा सुखेन नस् त्वमद्ययात् कुशलिकपालदृश्यसे भावं छन्दसमागतं फलोसं भवन्तम् अज आनन्दी मेदिति दृष्ट्या भवान् वर्तते अभ्युदयो भवतामेव सत्यमेतत् नास्ति दोषवतां भयमिति यदन् अद्य भिक्षुः व्याघ्रमुखात् परिहृष्टः यावदहम् इदानीमेव सूर्येत् अभ्युदय कृतम् आनन्दं पुरोधाय भगवतः पूर्वस्थली निवासिनः धूमवेलां प्रतिपालयामि अयं चातिप्रभृतः विरोधः पूर्वसम्बद्धो युवयोरस्तु शाश्वतः परस्पर प्रीतिकरः किरातार्जुनयोरिव भवनासेन यन्मया अपराधः कृतः तत् त्वां प्रसन्नहृदयं किमेदं वणि अर्थवत्ययं किं देप्यं करेमि यदि भगवान् प्रसन्नः किमतः परम् इच्छामि गच्छामि तः भवतु गच्छतु पुनर्दर्शनाय वासिये गच्छामि पुनर्दर्शनाय प्रिये देवसोमे गच्छामस्तः कपालम् प्राप्तार्था सन्तु सङ्घा अर्जन्यसंयतुभ्यं तपतु दिनकरो शीतघ्निर्नां गदेशे मुच्याच्छिच्यो विलम्बं सततमविमतः पण्डितः सन्तु सन्तो नीमान्तपन्तु विद्यां समधिगतयसा संस्कृतस्य सुतेजः